नारायणीयं दशकं 10 सृष्टिभेदाः वैकुण्ठवर्धितबलोत्तभवत्प्रसादात् अम्भोजयोनिरसृजत् किल जीवदेहान् स्नास्नूनि भूरुहमयानि तथा तिरश्चां जातिर्मनुष्यनिवहानपि देवभेदान् मिथ्याग्रहास्मि मतिरागविकोपभीतिः अज्ञानवृत्तिमिति पञ्चविधां सृष्ट्वा उत्तामतामसपदार्थविधानदूनः तेने त्वदीयचरणस्मरणं विशुद्ध्यै तावत् ससर्जमनसा सनकं सनन्दं भूयः सनातनमुनिं च सनत्कुमारं ते सृष्टिकर्मणि तु तेन नियुज्यमानाः त्वत्पादभक्तिरसिका च गृहुर्नवाणीं तावत् प्रकोपमुदितं प्रतिरुन्धतोऽस्य भ्रूमध्यतो जनिमृढो भवदेकदेशः नामानि मे कुरु पदानि च हाविरिञ्चेति आदौ रुरोध किल तेन सरुद्रनामा एकादशाह्वयतया च विभिन्नरूपं रुद्रं विधाय दयिता वनिताश्च दत्त्वा तावन्त्यदत्त च पदानि भवत्प्रणुन्नः प्राह प्रजाविरचनाय च सादरं तं रुद्राभिसृष्टभयदाकृतिरुद्रसङ्घ सम्पूर्यमाणभुवनत्रयभीतचेताः मामा प्रजासृजतपश्चरमङ्गलायेति आचष्टतं कमलभूर्भवदीरितात्मा तस्यातसर्गरसिकस्य मरीचिरत्रिः तत्राङ्गिराक्रतुमुनि पुलः पुलस्त्यः अङ्गादजायत भृगुश्च वसिष्ठदक्षौ श्रीनारदश्च भगवन् भवदङ्घ्रिदासः धर्मादिकानभिसृजन्नथ कर्दमं च वाणीं विधाय विधिरङ्गजसङ्कुलोऽभूत् त्वद्बोधितैः सनकदक्षमुखैस्तनूजैः उद्बोधितश्च विररामतमो विमुञ्चन् वेदान् पुराणनिवहानपि सर्वविद्याः कुर्वन् निजाननगणा चतुराननोऽसौ पुत्रेषु तेषु विनिधाय ससर्गवृद्धिः अप्राप्नुवंस्तव पदाम्बुजमाश्रितोऽभूत् जानन्नुपायमतदेहमजो विभज्य श्रीपुंसभावमभजन्म नु तद्वधूभ्यां ताभ्यां च मानुषकुलानि विवर्धयंस्त्वं गोविन्दमारुतपुरेश निरुन्दिरोगान् नारायणाखिलगुरो भगवान् नमस्ते।